श्रीगणेशाय नमः अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य बुधकौशिकऋषीः श्रीसीतारामचन्द्रो देवता अनुष्टुप्छन्दः सीताशक्तिः श्रीमत् हनुमानकीलकं श्रीरामचन्द्रप्रीत्यर्थे जपे विनियोगः अथ ध्यानं ध्यायेता जानबाहो ध्रुतशरधनुष्यं बद्धपद्मासनस्तं पीतं वासोऽवसानं नवकमलगलस्पर्धिनेत्रं प्रसन्नम् वामाङ्कारूढसीता मुखकमलमिलल्लोचनं नीरनामं नानालङ्कारदीप्तं दधतमुरुजटामण्डनं रामचन्द्रम् इति ध्यानम् चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैक अक्षरं पुंसा महापातकनाशनं ध्यात्वा नीलोत्पलक्ष्यामं रामं राजीवलोचनं जानकीलक्ष्मणोपेतं लक्ष्मणोपेतं जटामुकुटमण्डितम् धनुर्बाणपाणि नक्तं चरान्त स्वलीलया जगत्रातु माविर्भूतं विभुं रामरक्षां पठेत् प्राज्ञः पापधिनीं सर्वकामदां शिरो मे राघवः पातु बालं दशरथात्मजः कौसल्येयोदृशः पातु विश्वामित्रप्रियश्रुति घ्राणं पातु मखत्राता मुखं सौमित्रवत्सलः जिह्वाविद्यानिधि पातु कण्ठं भरतवन्दित स्कन्दो दिव्यायुधः पातु करोसि हृदयं मध्यं पातु खरध्वंसि नाभिं जामवदाश्रय सुग्रीवेश कटिपातु सक्स्तिनि हन्मत्प्रभो पूरूरघुत्तमः पातु रक्षकुलविनाशकृत जानुनी सेतकृतः पातु जङ्गे दशमुखान्तकः पादो श्रीधा पातु रामो अखिलं रामोऽवो एतां रामबलोपेतां रक्षाम्यः सुकृति पठेत् सचिरायुः सुखी पुत्री विजयी विनयी भवेत् पातालभूतलोणश्चद्मचारिणः न दृष्टमपि शक्तास्ते रक्षितं रामनाभिः रामेति रामभद्रेति रामचन्द्रेति वास्मरन् नरो न लिप्यते पापैः भुक्तिं मुक्तिं च विन्दति ജഗ്ജൈതൈകമന്ത്രേണ രാമ നിലിരക്ഷിതം യോ രാമകെ ജയമംഗലം ആദിഷ്ടമുദ്ധോ ബുധകൗശി ആരാമ കൽപക്ഷാ സകലാദ अभिरामस्तु लोकानां रामः राम श्रीमानसु तरुणोरूपसम्पन्नौ सुकुमारोलाक्षौ चीलकृष्णाजिलाम्बरौ दन्तो तापसौ ब्रह्मचारिणौ पुत्रौ दश भ्रातरौ रामलक्ष्मणौ शरण्यो सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मतां रक्षः प्रायेतां नो रघुत्तमौ आतसज्ज धनुषा विशुस्पृशा भक्षया शुधनिषङ्गिनो रक्षणाय मम राम लक्ष्मणावग्रताः पथि सदैव गच्छताम् सन्नद्धः कवची खड्गी चापबाणोधरो युव मनोरथ अस्माकं रामः पातु स लक्ष्मणाः रामो दाशरथि शूरो लक्ष्मणानुचरो बली तापुस्थः पुरुषः पूर्ण कौसल्ययो रघुत्तमः वेदान्तवेदो यज्ञेशः पुराणपुरुषोत्तमः जानकी वल्लभः श्रीमान् अप्रमेय पराक्रमः इत्येतानि च पण्डित्यं मद्भक्तः शत्रुयान् अश्ववेधादिकं पुण्यं प्राप्नोति संशयः रामं दुर्वादरश्यामं पद्माक्षं पीतवाससं स्तुवन्ति नादी दिव्यैः न ते संसारिणो नरः रामं लक्ष्मणपूर्वजं रघुवरं सीतापति सुन्दरं काकुसुन्दरां विप्रियं धार्मिकं राजन्द्रं सत्यसन्धं दशरथतमयं श्यामलं शान्तमुरुते वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणाय रामाय रामभदराय रामचन्द्राय वेधसे राम रघुनाथाय नाथाय सीताय पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम रामरणतरतश्च राम राम श्रीराम शरणं भव राम राम चरणो मनसा स्मरामि चरणो वचसा दृढानि चरणो शिरसा नमानि चरणो शरणं प्रपद्ये प्रपद्यमाता रामो मत्पिता राम स्वामी रामो मत्सखा रामचन्द सर्वस्वं मे रामचन्द्रोदयालु नान्यं न जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनतात्मजा पुरतो मारुतिः यस्य तं वन्दे रघुनन्दनं लुङ्काभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तम् श्रीरामचन्द्रं शरणं प्रपदे मनोजवं मारुतुल्यवेदं जितेन्द्रियं बुद्धिमत्तामीष्यं वाताज्मलं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये पूजन्तं राम, राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिरम् आपादं हर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् भर्जनं भवनम् अर्जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाभियता निशाचलचमो रामाय तस्मै नमः राम् नास्ति परायणं परतरं रामस्य दास्यस्महं रामे चित्तलया सदा भवतु मे भो राम मामुद्धर राम रामेति रामेति रमे रामे, रामे मनोरमे सहस्रनाम तत्तुल्यम् रामनाम वरानने इति श्रीबुधकौशिकविरचितम् श्रीराम रक्षास्तोत्रम् सम्पूर्णम् श्रीसीतारामचन्द्रार्पणम्